वही देव मनोहरा विनाकारिणी मूढ़ा गच्छन्ति परमन्दिरम् अवश्यं लघुतं यन्ति कृष्णपक्षे यथा शशि परोपकाराय फलन्ति वृक्षाः परोपकाराय वहन्ति नद्यः परोपकाराय दुहन्ति गावः परोपकारार्थमिदं शरीरम् नमन्ति फलिन वृक्षा नमन्ति गुणिनो जनाः शुष्कवृक्षाश्च मूर्खाश्च न नमन्ति कदाचन मलयाचन गन्धेन त्यन्दनं चन्दनायते तथा सजनः सङ्गेन दुर्जनः सजनायते रूपयौवनसम्पन्ना विशालकुलसम्भवः विद्याहीना न सेवन्ते निर्गन्धा इव किञ्चुकः दुर्बलस्य बलं राजा बालनं रोदनं बलम्